just taking place. Okay, thank you. Hare Krishna, everyone. Today we will be learning further essential important verses from Srimad Bhagavatam. Today we will Hare Krishna, everyone. Today we will be learning further important verses from Srimad Bhagavatam. We will learn from 1.5.18 onwards. Om Namo Bhagavate Vasudevaya. Om Namo Bhagavate Vasudevaya. Tasya Tasya eva hetoho prayateta kovidaha na labhyate yat Brahmatam yat brahmatam upari adhaha labhyate dukhavat anyataha sukham kalena sarvatra gabhir asaha नहीं asahi है. ओके. त्यस्यैव हेतो प्रयतेत कोविदः तस्यैव हेतो प्रयतेत तस्यैव हेतो प्रयतेत कोविदः न लभ्यते यद्भ्रमताम् उपर्यदः न लभ्यते यद्भ्रमताम् उपर्यदः तल्लभ्यते दुःखवत् अन्यतः सुखम्. आप देख के सुन के ठीक से बोलना, वर्ड को बदल देना. तल्लभ्यते दुःखवत् अन्यतः सुखम्. कालेन सर्वत्र गभीरहं रंहसा. कालेन सर्वत्र गभीररंहसा. अभी दो लाइन. तस्यैव हेतो प्रयतेत कोविदः न लभ्यते यद्भ्रमताम् उपर्यदः
तस्यैव हेतो न लभ्यते तल्लभ्यते दुःखवत् अन्यतः सुखं कालेन सर्वत्र गभीररंहसा तल्लभ्यते पूरा श्लोक। तस्यैव हेतो प्रयतेत कोविदः न लभ्यते यद् भ्रमातम् उपर्यदः तल्लभ्यते दुःखवदन्यतः सुखं कालेन सर्वत्र गभीररंहसा तस्यैव हेतो कोविदः न लभ्यते यद् भ्रमतामुपर्यदः तल्लभ्यते दुःखवदन्यतः कालेन सर्वत्र गभीररंहसा। इसका ट्रांसलेशन, persons who are actually intelligent and philosophically inclined should endeavor only for that purposeful end which is not obtainable even by wandering from the topmost planet Brahmaloka down to the lowest planet Patala. As far as happiness derived from sense enjoyment is concerned, it can be obtained automatically in course of time, just as in course of time we obtain miseries, even though we do not desire them. Beautiful shloka, line by line. तस्यैव हेतो प्रयतेत कोविदः तस्यैव हेतो प्रयतेत कोविदः न लभ्यते यद्भ्रमताम् उपर्यदः न लभ्यते यद्भ्रमताम् उपर्यदः न लभ्यते तल्लभ्यते दुःखवत् अन्यतः सुखम् तल्लभ्यते दुःखवदन्यतः सुखम् तल्लभ्यते दुःखवत् अन्यतः सुखम् तल्लभ्यते दुःखवदन्यतः सुखम् कालेन सर्वत्र गभीररंहसा सर्वत्र गभीररंहसा कालेन सर्वत्र गभीररंहसा कालेन सर्वत्र गभीररंहसा तस्यैव हेतो प्रयतेत कोविदः न लभ्यते यद्भ्रमताम् उपर्यदः तस्यैव हेतो प्रयतेत कोविदः न लभ्यते यद्भ्रमताम् उपर्यदः तस्यैव हेतो प्रयतेत कोविदः न लभ्यते यद्भ्रमताम् उपर्यदः तस्यैव हेतो प्रयतेत कोविदः न लभ्यते यद्भ्रमतामुपर्यदः तल्लभ्यते दुःखवत् अन्यतः सुखम् कालेन सर्वत्र गभीररंहसा
लभ्यते दुःखवदन्यथा सुखम् कालेन सर्वत्र कबीररंहसा। पूरा श्लोक। तस्यैव हेतो प्रयतेत कोविदः न लभ्यते यद्भ्रमतम् उपर्यदः तल्लभ्यते दुःखवत् अन्यतः सुखम् कालेन सर्वत्र गभीररंहसा। तस्यैव हेतो प्रयतेत कोविदः लभ्यते यत्प्रमताम् उपर्यदः लभ्यते दुःखवत् अन्यथा सुखम् कालेन सर्वत्र गभीररंहसा। One more time. तस्यैव हेतो प्रयतेत कोविदः न लभ्यते यद्भ्रमताम् उपर्यदः तल्लभ्यते दुःखवत् अन्यतः सुखम् कालेन सर्वत्र गभीररंहसा। तस्यैव हेतो प्रयतेत कोविदः न लभ्यते यत्प्रमतामुपर्यदः लभ्यते दुःखवत् अन्यथा सुखम् कालेन सर्वत्र कबीररंहसा। अगला श्लोक 1.5.20 इदं हि विश्वं भगवान् इव इतरः यतः जगत् स्थान निरोध संभवाः तत् हि स्वयं वेद भवान् तथा अपि ते प्रादेशमात्रं भवतः प्रदर्शितम्। लाइन बाय लाइन। इदं हि विश्वं भगवान् इवेतरः यतो जगत्स्थ न निरोध संभवाः तद्धि स्वयं वेद भवांस्तथापि ते प्रादेशमात्रं भवत प्रदर्शितम्। टू लाइन। इदं हि विश्वं भगवान् तरः यतो जगत्स्थ न निरोध संभवाः। इदं हि विश्वं भगवान् इवेतरो जगत् निरोध संभवाः। Made mistake in the second line. It is Jagatsthana Nirodha Sambhavaha. One more time you will say. Idam hi Vishwam Bhagavan Ivetaraha Yato Jagasthana Nirodha Sambhavaha.
इदं हि इदं हि विश्वं विश्वं भगवान् विधितरः यतो जगत्स्थाननिरोधसंभवाः इदं हि विश्वं भगवान् इवेतरः यतो जगत्स्थान निरोध संभवाः। इदं हि विश्वं भगवान् इवेतरः यतो जगत्स्थाननिरोधसंभवाः। तद्धि स्वयं वेद भवांस्तथापि ते प्रादेशमात्रं भवतः प्रदर्शितम्। तद्धि स्वयं वेद भवान् आदेशमात्रं भवतः प्रदर्शितम्। तद्धि स्वयं वेद भवांस्तथापि ते प्रादेशमात्रं भवतः प्रदर्शितम्। तद्धि स्वयं वेद भवांस्तथापि ते प्रादेशमात्रं भवतः प्रदर्शितम्। पूरा श्लोक। इदं हि विश्वं भगवान् इवेतरः यतो जगत्स्थान निरोध संभवाः। तद्धि स्वयं वेद भवांस्तथापि ते प्रादेशमात्रं भवतः प्रदर्शितम्। इदं हि विश्वं भगवान् इवेतरः यतो जगत्स्थाननिरोधसंभवाः स्वयं वेद ट्रांसलेशन देखेंगे। The Supreme Lord, personality of Godhead, is himself this cosmos, and still he is aloof from it. From him only has this cosmic manifestation emanated. In him it rests, and unto him it enters after annihilation. Your good self knows all about this. I have given only a synopsis. Idam hi vishwam bhagavan ivetarah. इदं हि विश्वं भगवान् Idam hi vishwam bhagavan ivetarah. इदं हि विश्वं Yato jagasthanam nirodha sambhavaah. यतो Yato jagatsthanam nirodha sambhavaah. Tadhi swayam veda bhavanstathapi te. Tadhi swayam veda bhavanstathapi te. Pradeshamatram bhavata pradarshitam. Pradeshamatram bhavata pradarshitam. Two line. Idam hi vishwam bhagavan ivetarah yato jagasthanam sthana nirodha sambhavaah. Tadhi swayam veda. I'm sorry, two line only. Yes, continue. इदं हि विश्वं
इदं हि विश्वं भगवान् इवेतरः यतो जगत्स्थान निरोध संभवाः इदं हि विश्वं विश्वं भगवान् भगवान् निरन्तरः ततो निरोध जगत्स्थाननिरोधसम्भवः तद्धि स्वयं वेद भावांस्तथापि ते प्रादेशमात्रं भवतः प्रदर्शितम् तद्धि स्वयं तथापि ते प्रादेशमात्रं तद्धि स्वयं वेद भवांस्तथापि ते प्रादेशमात्रं भवतः प्रदर्शितम् तद्धि स्वयं तथापि ते भवता प्रदर्शितम् पूरा श्लोक इदं हि विश्वं भगवान् इवेतरः यतो जगत्स्थान निरोध संभवाः तद्धि स्वयं वेद भावांस्तथापि ते प्रादेशमात्रं भवतः प्रदर्शितम् इदं हि विश्वं भगवानितरः यतो जगत् निरोध संभवः तद्धि स्वयं तथापि ते आदेशमात्रं भवता प्रदर्शितम्. One more time. इदं हि विश्वं भगवान् इवेतरः यतो जगत्स्थान निरोध संभवाः तद्धि स्वयं वेद भावांस्तथापि ते प्रादेशमात्रं भवतः प्रदर्शितम् इदं विश्वं भगवानितरः तो जगत्स्थान निरोध संभवः तद्धि स्वयं भगवांस्तथापि ते आदेशमात्रं भवता प्रदर्शितम्. आज सीखा हुआ 2 श्लोक मेरे से पारायण होगा, आप सिर्फ सुनना। वर्स नंबर 1.5.18 and 20. तस्यैव हेतो प्रयतेत कोविदः न लभ्यते यद्भ्रमताम् उपर्यदः तल्लभ्यते दुःखवदन्यत सुखम् कालेन सर्वत्र गभीररंहसा इदं हि विश्वं भगवान् इवेतरः यतो जगत्स्थान निरोध संभवाः तद्धि स्वयं वेद भावांस्तथापि ते प्रादेशमात्रं भवतः प्रदर्शितम्. Repeat after me. Hare Krishna Hare Krishna हरे कृष्णा हरे कृष्णा Krishna Krishna Hare Hare Krishna कृष्णा Hare हरे हरे Hare Rama Hare Rama हरे राम Rama Rama Hare Hare राम